श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। अचिरेणैव कालेन। अचिरेणैव कालेन। प्राप्स्यामेव मनोरथम्। प्राप्स्यामेव मनोरथम्। अचिरेणैव कालेन। अचिरेणैव कालेन। प्राप्स्यामेव मनोरथम्। प्राप्स्यामेव मनोरथम्। दुष्प्रस्थानोऽयमाभाति। दुष्प्रस्थानोऽयमाभाति। सर्वेषां वो विपर्ययः। सर्वेषां वो विपर्ययः। दुष्प्रस्थानोऽयमाभाति। दुष्प्रस्थानोऽयमाभाति। सर्वेषां वो विपर्ययः। सर्वेषां वो विपर्ययः। अचिरेणैव कालेन प्राप्स्यामेव मनोरथम्। दुष्प्रस्थानोऽयमाभाति। सर्वेषां वो विपर्ययः। यादृशानीह दृश्यन्ते। यादृशानीह दृश्यन्ते। लङ्कायाम् अशुभानि वै। लङ्कायाम् अशुभानि वै। यादृशानीह दृश्यन्ते। यादृशानीह दृश्यन्ते। लङ्कायाम् अशुभानि वै। लङ्कायाम् अशुभानि वै। अचिरेणैव कालेन। अचिरेणैव कालेन। भविष्यति हतप्रभा। भविष्यति हतप्रभा। अचिरेणैव कालेन। अचिरेणैव कालेन। भविष्यति हतप्रभा। भविष्यति हतप्रभा। यादृशानीह दृश्यन्ते लङ्कायामशुभानि वै। अचिरेणैव कालेन भविष्यति हतप्रभा। नूनं लङ्का हते पापे। नूनं लङ्का हते पापे। रावणे राक्षसाधमे। रावणे राक्षसाधमे। नूनं लङ्का हते पापे। नूनं लङ्का हते पापे। रावणे राक्षसाधमे। रावणे राक्षसाधमे। शोषं यास्यति दुर्धर्ष। शोषं यास्यति दुर्धर्ष। प्रमदा विधवा यथा। प्रमदा विधवा यथा। शोषं यास्यति दुर्धर्ष। शोषं यास्यति दुर्धर्ष। प्रमदा विधवा यथा। प्रमदा विधवा यथा। नूनं लङ्का हते पापे रावणे राक्षसाधमे। शोषं यास्यति दुर्धर्ष प्रमदा विधवा यथा। पुण्योत्सवसमुत्था च। पुण्योत्सवसमुत्था च। नष्टभर्त्री स राक्षसी। नष्टभर्त्री स राक्षसी। पुण्योत्सवसमुत्था च। पुण्योत्सवसमुत्था च। नष्टभर्त्री स राक्षसी। नष्टभर्त्री स राक्षसी। भविष्यति पुरी लङ्का। भविष्यति पुरी लङ्का। नष्टभर्त्री यथाङ्गना। नष्टभर्त्री यथाङ्गना। भविष्यति पुरी लङ्का। भविष्यति पुरी लङ्का। नष्टभर्त्री यथाङ्गना। नष्टभर्त्री यथाङ्गना। पुण्योत्सवसमुत्था च नष्टभर्त्री स राक्षसी। भविष्यति पुरी लङ्का नष्टभर्त्री यथाङ्गना। नूनं राक्षसकन्यानां। नूनं राक्षसकन्यानां। रुदन्तीनां गृहे गृहे। रुदन्तीनां गृहे गृहे। नूनं राक्षसकन्यानां। नूनं राक्षसकन्यानां। रुदन्तीनां गृहे गृहे। रुदन्तीनां गृहे गृहे। श्रोष्यामि न चिरादेव। श्रोष्यामि न चिरादेव। दुःखार्तानामिह ध्वनिम्। दुःखार्तानामिह ध्वनिम्। श्रोष्यामि न चिरादेव। श्रोष्यामि न चिरादेव। दुःखार्तानामिह ध्वनिम्। दुःखार्तानामिह ध्वनिम्। नूनं राक्षसकन्यानां रुदन्तीनां गृहे गृहे। श्रोष्यामि न चिरादेव। दुःखार्तानामिह। उत्पातानामिह ध्वनिम्। सान्धकारा हतद्योता। सान्धकारा हतद्योता। हतराक्षसपुङ्गवा। हतराक्षसपुङ्गवा। सान्धकारा हतद्योता। सान्धकारा हतद्योता। हतराक्षसपुङ्गवा। हतराक्षसपुङ्गवा। भविष्यति पुरी लङ्का। भविष्यति पुरी लङ्का। निर्दग्धा रामसायकैः। निर्दग्धा रामसायकैः। भविष्यति पुरी लङ्का। भविष्यति पुरी लङ्का। निर्दग्धा रामसायकैः। निर्दग्धा रामसायकैः। सान्धकारा हतद्योता हतराक्षसपुङ्गवा। भविष्यति पुरी लङ्का निर्दग्धा रामसायकैः। यदि नाम स शूरो माम्। यदि नाम स शूरो माम्। रामो रक्तान्तलोचनः। रामो रक्तान्तलोचनः। यदि नाम स शूरो माम्। यदि नाम स शूरो माम्। रामो रक्तान्तलोचनः। रामो रक्तान्तलोचनः। जानीयाद्वर्तमानां हि। जानीयाद्वर्तमानां हि। रावणस्य निवेशने। रावणस्य निवेशने। जानीयाद्वर्तमानां हि। जानीयाद्वर्तमानां हि। रावणस्य निवेशने। रावणस्य निवेशने। यदि नाम स शूरो माम् रामो रक्तान्तलोचनः। जानीयाद्वर्तमानां हि रावणस्य निवेशने। अनेन तु नृशंसेन। अनेन तु नृशंसेन। रावणेनाधमेन मे। रावणेनाधमेन मे। अनेन तु नृशंसेन। अनेन तु नृशंसेन। रावणेनाधमेन मे। रावणेनाधमेन मे। समयो यस्तु निर्दिष्टः। समयो यस्तु निर्दिष्टः। तस्य कालोऽयमागतः। तस्य कालोऽयमागतः। समयो यस्तु निर्दिष्टः। समयो यस्तु निर्दिष्टः। तस्य कालोऽयमागतः। तस्य कालोऽयमागतः। अनेन तु नृशंसेन रावणेनाधमेन मे। समयो यस्तु निर्दिष्टः। तस्य कालोऽयमागतः। स च मे विहितो मृत्युः। स च मे विहितो मृत्युः। अस्मिन् दुष्टेन वर्तते। अस्मिन् दुष्टेन वर्तते। स च मे विहितो मृत्युः। स च मे विहितो मृत्युः। अस्मिन् दुष्टेन वर्तते। अस्मिन् दुष्टेन वर्तते। अकार्यं येन जानन्ति। अकार्यं येन जानन्ति। नैरुताः पापकारिणः। नैरुताः पापकारिणः। अकार्यं येन जानन्ति। अकार्यं येन जानन्ति। नैरुताः पापकारिणः। नैरुताः पापकारिणः। स च मे विहितो मृत्युः। अस्मिन् दृष्टेन वर्तते। अकार्यं येन जानन्ति। नैरुताः पापकारिणः। अधर्मा तु महोत्पातः। अधर्मा तु महोत्पातः। भविष्यति हि साम्प्रतम्। भविष्यति हि साम्प्रतम्। अधर्मा तु महोत्पातः। अधर्मा तु महोत्पातः। भविष्यति हि साम्प्रतम्। भविष्यति हि साम्प्रतम्। नैते धर्मं विजानन्ति। नैते धर्मं विजानन्ति। राक्षसा पिशिताशनाः। राक्षसा पिशिताशनाः। नैते धर्मं विजानन्ति। नैते धर्मं विजानन्ति। राक्षसा पिशिताशनाः। राक्षसा पिशिताशनाः। अधर्मा तु महोत्पातः। भविष्यति हि साम्प्रतम्। नैते धर्मं विजानन्ति। राक्षसा पिशिताशनाः। ध्रुवं मां प्रातराशार्थे। ध्रुवं मां प्रातराशार्थे। राक्षसः कल्पयिष्यति। राक्षसः कल्पयिष्यति। ध्रुवं मां प्रातराशार्थे। ध्रुवं मां प्रातराशार्थे। राक्षसः कल्पयिष्यति। राक्षसः कल्पयिष्यति। साहं कथं चरिष्यामि। साहं कथं चरिष्यामि। तं विना प्रियदर्शनम्। तं विना प्रियदर्शनम्। साहं कथं चरिष्यामि। साहं कथं चरिष्यामि। तं विना प्रियदर्शनम्। तं विना प्रियदर्शनम्। ध्रुवं मां प्रातराशार्थे राक्षसः कल्पयिष्यति। साहं कथं चरिष्यामि। तं विना प्रियदर्शनम्। रामं रक्तान्तनयनम्। रामं रक्तान्तनयनम्। अपश्यन्ती सुदुःखिता। अपश्यन्ती सुदुःखिता। रामं रक्तान्तनयनम्। रामं रक्तान्तनयनम्। अपश्यन्ती सुदुःखिता। अपश्यन्ती सुदुःखिता। यदि कश्चित् प्रदाता मे। यदि कश्चित् प्रदाता मे। विषस्याद्य भवेदिह। विषस्याद्य भवेदिह। यदि कश्चित् प्रदाता मे। यदि कश्चित् प्रदाता मे। विषस्याद्य भवेदिह। विषस्याद्य भवेदिह। रामं रक्तान्तनयनम् अपश्यन्ति सुदुःखिता। यदि कश्चित् प्रदाता मे। विषस्याद्य भवेदिह। क्षिप्रं वैवस्वतं देवं। क्षिप्रं वैवस्वतं देवं। पश्येयं पतिना विना। पश्येयं पतिना विना। क्षिप्रं वैवस्वतं देवं। क्षिप्रं वैवस्वतं देवं। पश्येयं पतिना विना। पश्येयं पतिना विना। नाजाना जीवतीं रामः। नाजाना जीवतीं रामः। समां लक्ष्मणपूर्वजः। समां लक्ष्मणपूर्वजः। नाजाना जीवतीं रामः। नाजाना जीवतीं रामः। समां लक्ष्मणपूर्वजः। समां लक्ष्मणपूर्वजः। क्षिप्रं वैवस्वतं देवं पश्येयं पतिना विना। नाजाना जीवतीं रामः समां लक्ष्मणपूर्वजः। जानन्तौ तौ न कुर्याताम्। जानन्तौ तौ न कुर्याताम्। नोर्व्याहि मम मार्गणम्। नोर्व्याहि मम मार्गणम्। जानन्तौ तौ न कुर्याताम्। जानन्तौ तौ न कुर्याताम्। नोर्व्याहि मम मार्गणम्। नोर्व्याहि मम मार्गणम्। नूनं ममैव शोकेन। नूनं ममैव शोकेन। सवीरो लक्ष्मणाग्रजः। सवीरो लक्ष्मणाग्रजः। नूनं ममैव शोकेन। नूनं ममैव शोकेन। सवीरो लक्ष्मणाग्रजः। सवीरो लक्ष्मणाग्रजः। जानन्तौ तौ न कुर्याताम्। नोर्व्याहि मम मार्गणम्। नूनं ममैव शोकेन। सवीरो लक्ष्मणाग्रजः। देवलोकमितो यातः। देवलोकमितो यातः। त्यक्त्वा देहं महीतले। त्यक्त्वा देहं महीतले। देवलोकमितो यातः। देवलोकमितो यातः। त्यक्त्वा देहं महीतले। त्यक्त्वा देहं महीतले। धन्या देवा स गन्धर्वाः। धन्या देवा स गन्धर्वाः। सिद्धाश्च परमर्षयः। सिद्धाश्च परमर्षयः। धन्या देवा स गन्धर्वाः। धन्या देवा स गन्धर्वाः। सिद्धाश्च परमर्षयः। सिद्धाश्च परमर्षयः। देवलोकमितो यातः। त्यक्त्वा देहं महीतले। धन्या देवा स गन्धर्वाः। सिद्धाश्च परमर्षयः। मम पश्यन्ति ये नाथं। मम पश्यन्ति ये नाथं। रामं राजीवलोचनं। रामं राजीवलोचनं। मम पश्यन्ति ये नाथं। मम पश्यन्ति ये नाथं। रामं राजीवलोचनं। रामं राजीवलोचनं। अथवा नहि तस्यार्थः। अथवा नहि तस्यार्थः। धर्मकामस्य धीमतः। धर्मकामस्य धीमतः। अथवा न हि तस्यार्थः। अथवा न हि तस्यार्थः। धर्मकामस्य धीमतः। धर्मकामस्य धीमतः। मम पश्यन्ति येनातं रामं राजीवलोचनम्। अथवा न हि तस्यार्थः। धर्मकामस्य धीमतः। मया रामस्य राजर्षेः। मया रामस्य राजर्षेः। भार्यया परमात्मनः। भार्यया परमात्मनः। मया रामस्य राजर्षेः। मया रामस्य राजर्षेः। भार्यया परमात्मनः। भार्यया परमात्मनः। दृश्यमाने भवेत् प्रीतिः। दृश्यमाने भवेत् प्रीतिः। सौहृदं नास्त्यपश्यतः। सौहृदं नास्त्यपश्यतः। दृश्यमाने भवेत् प्रीतिः। दृश्यमाने भवेत् प्रीतिः। सौहृदं नास्त्यपश्यतः। सौहृदं नास्त्यपश्यतः। मया रामस्य राजर्षेः भार्यया परमात्मनः। दृश्यमाने भवेत् प्रीतिः। सौहृदं नास्त्यपश्यतः। नाशयन्ति कृतघ्नास्तु। नाशयन्ति कृतघ्नास्तु। न रामो नाशयिष्यति। न रामो नाशयिष्यति। नाशयन्ति कृतघ्नास्तु। नाशयन्ति कृतघ्नास्तु। न रामो नाशयिष्यति। न रामो नाशयिष्यति। किं नु मेन गुणा केचित्। किं नु मेन गुणा केचित्। किं वा भाग्यक्षयो मम। किं वा भाग्यक्षयो मम। किं नु मेन गुणा केचित्। किं नु मेन गुणा केचित्। किं वा भाग्यक्षयो मम। किं वा भाग्यक्षयो मम। नाशयन्ति कृतघ्नास्तु न रामो नाशयिष्यति। किं नु मेन गुणा केचित्। किं वा भाग्यक्षयो मम। याहं सीदामि रामेण। याहं सीदामि रामेण। हीना मुख्येन भामिनी। हीना मुख्येन भामिनी। याहं सीदामि रामेण। याहं सीदामि रामेण। हीना मुख्येन भामिनी। हीना मुख्येन भामिनी। श्रेयो मे जीवितान्मर्तुं। श्रेयो मे जीवितान्मर्तुं। विहीनाया महात्मनः। विहीनाया महात्मनः। श्रेयो मे जीवितान्मर्तुं। श्रेयो मे जीवितान्मर्तुं। विहीनाय महात्मनः। विहीनाय महात्मनः। याहं सीदामि रामेण हीना मुख्येन भामिनी। श्रेयो मे जीवितान्मर्तुं विहीनाय महात्मनः। रामाद् अक्लिष्टचारित्रात्। रामाद् अक्लिष्टचारित्रात्। शूरा शत्रुनिबर्हणात्। शूरा शत्रुनिबर्हणात्। रामाद् अक्लिष्टचारित्रात्। रामाद् अक्लिष्टचारित्रात्। शूरा शत्रुनिबर्हणात्। शूरा शत्रुनिबर्हणात्। अथवा न्यस्तशस्त्रौ तौ। अथवा न्यस्तशस्त्रौ तौ। वने मूलफलाशिनौ। वने मूलफलाशिनौ। अथवा न्यस्तशस्त्रौ तौ। अथवा न्यस्तशस्त्रौ तौ। वने मूलफलाशिनौ। वने मूलफलाशिनौ। रामादक्लिष्टचारित्रात् शूरा शत्रुनिबर्हणात्। अथवा न्यस्तशस्त्रौ तौ वने मूलफलाशिनौ। भ्रातरौ हि नरश्रेष्ठौ। भ्रातरौ हि नरश्रेष्ठौ। संवृत्तौ वनगोचरौ। संवृत्तौ वनगोचरौ। भ्रातरौ हि नरश्रेष्ठौ। भ्रातरौ हि नरश्रेष्ठौ। संवृत्तौ वनगोचरौ। संवृत्तौ वनगोचरौ। अथवा राक्षसेन्द्रेण। अथवा राक्षसेन्द्रेण। रावणेन दुरात्मना। रावणेन दुरात्मना। अथवा राक्षसेन्द्रेण। अथवा राक्षसेन्द्रेण। रावणेन दुरात्मना। रावणेन दुरात्मना। भ्रातरौ हि नरश्रेष्ठौ संवृत्तौ वनगोचरौ। अथवा राक्षसेन्द्रेण रावणेन दुरात्मना। छद्मना साधितौ शूरौ। छद्मना साधितौ शूरौ। भ्रातरौ रामलक्ष्मणौ। भ्रातरौ रामलक्ष्मणौ। छद्मना साधितौ शूरौ। छद्मना साधितौ शूरौ। भ्रातरौ रामलक्ष्मणौ। भ्रातरौ रामलक्ष्मणौ। साहमेवं गते काले। साहमेवं गते काले। मर्तुमिच्छामि सर्वथा। मर्तुमिच्छामि सर्वथा। साहमेवं गते काले। साहमेवं गते काले। मर्तुमिच्छामि सर्वथा। मर्तुमिच्छामि सर्वथा। छद्मना साधितौ शूरौ भ्रातरौ रामलक्ष्मणौ। साहमेवं गते काले मर्तुमिच्छामि सर्वथा। न च मे विहितो मृत्युः। न च मे विहितो मृत्युः। अस्मिन् दुःखेऽपि वर्तते। अस्मिन् दुःखेऽपि वर्तते। न च मे विहितो मृत्युः। न च मे विहितो मृत्युः। अस्मिन् दुःखेऽपि वर्तते। अस्मिन् दुःखेऽपि वर्तते। धन्या खलु महात्मानो। धन्या खलु महात्मानो। मुनयः त्यक्तकिल्बिषाः। मुनयः त्यक्तकिल्बिषाः। धन्या खलु महात्मानो। धन्या खलु महात्मानो। मुनयः त्यक्तकिल्बिषाः। मुनयः त्यक्तकिल्बिषाः। न च मे विहितो मृत्युः। अस्मिन् दुःखेऽपि वर्तते। धन्या खलु महात्मानो। मुनयः त्यक्तकिल्बिषाः। जितात्मानो महाभाग। जितात्मानो महाभाग। येषां नस्तः प्रिया प्रिये। येषां नस्तः प्रिया प्रिये। जितात्मानो महाभाग। जितात्मानो महाभाग। येषां नस्तः प्रिया प्रिये। येषां नस्तः प्रिया प्रिये। प्रिया न सम्भवेत् दुःखम्। प्रिया न सम्भवेत् दुःखम्। अप्रिया नाधिकं भयम्। अप्रिया नाधिकं भयम्। प्रिया न सम्भवेत् दुःखम्। प्रिया न सम्भवेत् दुःखम्। अप्रिया नाधिकं भयम्। अप्रिया नाधिकं भयम्। जितात्मानो महाभाग। येषां नस्तः प्रिया प्रिये। प्रिया न सम्भवेत् दुःखम्। अप्रिया नाधिकं भयम्। ताभ्यां हि ये वियुज्यन्ते। ताभ्यां हि ये वियुज्यन्ते। नमस्तेषां महात्मनां। नमस्तेषां महात्मनां। ताभ्यां हि ये वियुज्यन्ते। ताभ्यां हि ये वियुज्यन्ते। नमस्तेषां महात्मनां। नमस्तेषां महात्मनां। साहं त्यक्ता प्रियार्हेण। साहं त्यक्ता प्रियार्हेण। रामेण विदितात्मना। रामेण विदितात्मना। साहं त्यक्ता प्रियार्हेण। साहं त्यक्ता प्रियार्हेण। रामेण विदितात्मना। रामेण विदितात्मना। प्राणां त्यक्ष्यामि पापस्य। प्राणां त्यक्ष्यामि पापस्य। रावणस्य गतावशम्। रावणस्य गतावशम्। प्राणां त्यक्ष्यामि पापस्य। प्राणां त्यक्ष्यामि पापस्य। रावणस्य गतावशम्। रावणस्य गतावशम्। ताभ्यां हि ये वियुज्यन्ते। नमस्तेषां महात्मनां। साहं त्यक्ता प्रियार्हेण। रामेण विदितात्मना। प्राणां त्यक्ष्यामि पापस्य। रावणस्य गतावशम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे प्राणत्यागसम्प्रधारणं नाम षड्विंशः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय।